ह्रीङ्काराङ्कित हेमवर्णमहिमा ह्रीङ्कारनादप्रिये हस्तयोर्घ्यं समर्पयामि तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेणस्य तां त्वां वृणे कारुण्यामृतवारिधे तदखिलं सन्तुष्टये कल्प्यताम् आतम्यार्थमिदं प्रकल्पितमहं गृह्णातु ते साम्भवे मुखे शुद्धातमनीयं समर्पयामि तस्य फलानि तपसानुदन्तु मायान्तरायास्तबाह्याः लक्ष्मी भक्त्यानीतमिदं मया तु सपगे सन्नारिकेलाम्बुभिः वस्त्रं दासुति ते त्रिलोकजननी गृह्णी स्वमाहेश्वरी मधुपर्कं समर्पयामि आपो इष्ठामयो भुवस्थान ऊर्जे दधातना यो वः शिवतमोरसस्तस्य वाजयते अनः अस्मारङ्गमामवो यस्य क्षजाय जन्वथा औपचारिकस्नानं समर्पयामि आप्यायस्व समेत ते विश्वतस्वमवृष्णियम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवते क्षीरेण स्नपयामि सुरभिनो मुखाकरत्प्रणायोगं चिदाजत दीनामवित्रियवद शुक्रमसि ज्योतिरसि तेजोसि देवो वत्सवितोत्पुनः त्वच्छत्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः दीनामवित्रियवद मधुवातारुतायते मधुक्षरन्ति सिन्धवः मधुनक्तमुतोदसि मधुमत्पार्थिवपुंरदः मधुमानो वनस्पतिर्मधुमागं वस्तु सूर्यः प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती मधुना स्नपयामि स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमागुम् अदाभ्यः दीनामवित्रियवद या फलिनीर्याः फलाः पुष्पायास्तपुष्पिनीः प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती फलोदकेन स्नपयामि ॐ नमस्ते अस्तु तन्मने बाहुभ्यामुदते नमः शिवादरव्यायातपदयानो रुद्रमणया तयानस्तनवादन्दमया गिरिदन्नाविदागसेः शिवाङ्गिरित्रदाङ्गुरमाहिकं सेः पुरदं जगद यथा नः सर्वविज्जगदयक्ष्मकं सुमनासत अहेकस्य सर्वान् दम्भयन् सर्वाश्च यातु धान्यः एतेमागं रुद्राभितो दिक्षुश्रिता सहस्रतो वै साकं मेणयेमहे उतैनं गोपादृजन्नदृजन्नदहार्यः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुते ब्रह्मन्सधन्वनत्वमुभयोरार्तियोज्याम् अवदत्यधनुस्त्वकं सहस्राक्षजते दते विद्यन्दनः कपर्दिनो विशल्यो वानवागुम् उत याते तिर्मीढस्तमस्ते भवोपते धनुः नमस्ते अस्त्वा यथा जानादताय दृष्टवे
परिते धन्वनो एतिरस्मान् वृणक्तु विश्वतः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय शिवाय श्रीमन्महादेवाय नमः वृक्षेभ्यो ऋकेशेभ्यः पशूनां पतये नमो नमः सत्पिन्दराय त्विधीमते पतये नमो नमो बभ्रदाय विव्याधिनेन्नानां पतये नमो नमो ऋकेशायोपवीतिने पुष्ट पतये नमो नमो भवस्य हेत्ये जगदां पतये नमो नमो रुद्राय तथा विनेक्षेत् पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये मन्त्रिणे वारिदाय कक्षाणां पतये नमो नमो भवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दये देवत्ये पतये नमो नमः कृष्णवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निव्याधिनः व्याधिनीनां पतये नमो नमः ककुभाय निचङ्गिने सेनानां पतये सुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये परितराजारण्यानां पतये नमो नमः सर्काविभ्यो दिगागुं दद्भ्यमुत्नतां पतये नमो नमो सिमभ्यो नक्कञ्चनभ्यः प्रकृन्त पतये नमो नमो स्नेतिने गिरिचराय कुलुञ्चानां पतये नमो नमः सुमभ्यो धन्वाविद्भ्यश्च वो नमो तन्वानेभ्यः प्रतिददानेभ्यश्च वो नमो नमः यच्छद्भ्यो विदुद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो दाग्रद्भ्यश्च वो नमो तिष्ठद्भ्यो दावद्भ्यश्च वो नमो नमः सभाभ्यश्च सभापतिभ्यश्च वो नमो नमो हस्वे स्वपतिभ्यश्च वो नमः नमः व्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नमो गणाभ्यस्त्रुगुंहतेभ्यो वो नमो नमो कृत्सेभ्यो कृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः ईतभ्यश्च वो नमो नमः तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलाल कर्मारेभ्यश्च वो नमो नमः पुण्यस्तेभ्यो निषादेभ्यश्च वो नमो नमो इसकृभ्यो धन्वक वो नमो नमो मृगयेभ्यः स्वनिभ्यश्च वो नमो नमः स्वभ्यस्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नमः कवर्धिने च व्युक्तकेशाय च नमः सहस्राक्षाय च ततधन्वने च नमो गिरिजाय च दिविविष्टाय च नमो मीरुस्तमये समते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वरिजे नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः सवेदाजिराय च नमः शीघ्र्याय च शीभ्याय च नमः स्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय नमः पूर्वदाय च परदाय च नमो मध्यमाय च भगवन्मो जगन्याय च बुद्ध्याय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमो उर्वर्याय च कल्याय च नमः वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः सुसेनाय च सुरताय च नमः विन्दते च नमो वर्मिने
यन्दतत्पदे दरिद्रन्नीललोहिता एषां वरुदानामेषां वधूनां मा भैर्मा रोमो एषां किञ्चनाममत शिवा रुद्रस्य भेदते दयानो मृडदीवते मतद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननादरम् यच्छन्तयो समनुरायते पिता ततस्यामतमरुद्रप्रणीतौ मानवधीः पितरं मोदमातरं प्रियामानस्तनुवो रुद्ररीरितः वीरान्मानो रुद्रभामितोपधीरविस्मन्तो नमता विधेमते रक्षातनोदितदेव प्रोक्ष्यथा च न शर्मय सद्विपरः मृडाचरित्रे रुद्रस्तमानो अन्यन्ते अस्मन्निव बन्धु सेनाः अवस्थिरा भगवद्भक्तनुस्वमीढ्वस्तोकायतनयाय मृडया परमे वृक्षाय तन्निधाय कृत्तिं वसानहातरपिनागं बिभ्रदागहि यास्ते सहस्रकं एतयोन्यमस्मन्निव बन्धुताः आसामीसानो भगवः पराधीनामुखाकृते एताकं सात्रयोजने वदन्वानि तन्मते नीलग्रीवासिधिकण्ठा सर्वादाक्षमातरा नीलग्रीवासिधिकण्ठा दिवगुं रुद्रापश्रिताः ये वृक्षेत तस्मिन्दरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विजिकातः कवर्जिनः यन्नेषु विविद्यन्ति पात्रेषु विपदो धनाना एव साम्बधिरक्षैलवृदायव्यतः ये तीर्थानि प्रचरन्ति सुखावन्तो निसङ्गिनः एतावन्तश्च भूयागं तत्सदितो रुद्राभितस्थिर एतागं दात्रयोजने वदन्वाय तन्मते नमो रुद्रेभ्यो ये पृथिव्यायेऽन्तरिक्षे ये दिवि ये सामन्नं परसमितवस्तेभ्यो ददप्रातीर्ददक्षिणा ददप्रतीतीर्दतो ते तीर्दतोर्ध्वास्तेभ्यो नमस्ते तदेन्द्विस्मायश्च नोद्वे चितं भोजम्बे ददामि त्र्यम्बकैयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नो यो अक्षयो ददेत यो रुद्रो विश्वापवना विवेद तस्मै रुद्राय नमोऽस्तु एते सहस्रमयदम्बासा मृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानां ग्रन्थिरतिरुद्रामाविदान्तकः येनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवो अग्ना विष्णो ददोदते मा वर्धन्तवाङ्गिरः यम्नेर्वादे विरामिदं वादस्तमे पदवस्तमे पयदस्तमे दीतस्तमे कदस्तमे स्वरस्तमे श्लोकस्तमे सावस्तमे चित्तमे सुवस्तमे प्राणस्तमे ज्ञानस्तमे दस्तमे चित्तसमागतन् वाक्तमे मनस्तमे दक्षस्तमे श्रोत्रस्तमे दक्षस्तमे बलस्तमे सहस्तमायस्तमे दयातमहात्मा तनोस्तमे जन्मतमे वर्मद ज्ञानतमे स्थानतमे परोगुंसतमे शरीर जैत्यन्तमातमत्यन्तमे मन्यस्तमे भामस्तमे मस्तमे भत् देमातमे मयमातमे वयमातमे पथिम परस्मातमे द्रागुयातमे वृद्धन्तमे वृद्धे
अस्मातमे मृत्तिकातमे गणगतमे पर्वता सिकतातमे वनस्पतयतमे रन्नन् तपस्तमे चामन्तमे रोहन्तमे कृष्णमः तीर्थतमे ओजतयतमे कुट्टपच्चन्तमे कुट्टपच्चन् याम्यातमे पदमारण्यात यज्ञकल्पन्ता मित्तन्तमे मित्त भूतन्तमे भूतन्तमे वदतमे वदतन्तमे कर्मतमे तत्तमे यमतमे दैतमे अगतस्तमे अग्नितमे इन्द्रतमे सोमतमे इन्द्रतमे सवितातमे इन्द्रतमे सरस्वतीतमे पूषातमे इन्द्रतमे बृहस्पतितमे इन्द्रतमे मित्रतमे इन्द्रतमे वरुणतमे इन्द्रतमे विष्णुतमे इन्द्रतमे विष्णुतमे इन्द्रतमे मरुततमे इन्द्रतमे विश्वतमे दे पृथिवीतमे इन्द्रतमे अंतरिक्षतमे इन्द्रतमे द्यौतमे इन्द्रतमे इन्द्रतमे इन्द्र मूर्धातमे इन्द्रतमे अगम जतमे आत्मे तमे दाब्दतमे तमे समपाकं सर्यामतमे दावादवतमे नेत्रावरतमे जनतमे शुक्रतमे बंदितमे गगनतमे वैपदेवतमे ध्रुवतमे सरतमे दघातमे दघातमे वैपदेवतमे महत्पदेयातमे महेन्द्रतमे आदित्यतमे सावित्रतमे पौष्णतमे पार्थिवदत्तमे आरयोधरतमे विद्वत्तमे परयतमे वेदतमे दृष्टिघातमे तत्तमे दमदातमे परमातमे दजवरतमे दोकरज पूतबुद्धमातमनियतमाग्ने अविदातमे गुहातमे परतमे पुरोराजा पदतातमे वबुधतमे सगाकारतमे अग्नितमे कर्मतमे अर्कतमे सूर्य प्राणतमे समेधतमे पृथिवीतमे ददतमे ददतमे जो क्वरीरङ्कुलयोजतमे यज्ञकल्पन्तामृतमे सामतमे सो यदतमे दीक्षातमे तपतमे दत्तमे व्रततमे होरात्रि वृत्याप्रात्रधन्दर यज्ञेन कल्पिता गर्भात्तमे वत्तात्तमे त्रिगवित्तमे त्रिगवितमे द्यवात्तमे पंचावित्तमे पंचावितमे त्रिवत्सतमे त्रिवत्सातमे त्रियवातमे त्रियोहि पंचवातमे पंचोहितमे पदातमे तपतमे वेयत्तमे अद्वान्तमे प्राणो यज्ञेन कल्पदा मानो यज्ञेन कल्पदा यज्ञेन कल्पदा चक्षुर्यज्ञेन कल्पदा कल्पश्रोत्र मनो यज्ञेन कल्पदा वाक् यज्ञेन आत्मा यज्ञेन कल्पदा यज्ञो यज्ञेन कल्पदा एकातमे तत्तमे पंचतमे सप्ततमे नवदतमे एकविंशतितमे त्रयोदशतमे पंचदशतमे सप्तदशतमे नवदशतमे एकविंशतितमे त्रयोविंशतितमे पंचविंशतितमे सप्तविंशतितमे चौदशतमे द्वादशतमे षोडशतमे विंशतितमे चतुर्विंशतितमे ताविंशतितमे द्वात्रिंशत्तमे चतुर्विंशत्तमे चत्वारिंशत्तमे चत्वारिंशत्तमे वादसप्तवत्तापदवत्तापदचक्रदत्तवत्तम विराते बहो मनोयज्ञने बृहस्पतिरग्धामदाय जगज्जगदीश्वर सोऽप्तवातपतिविमातर्मामाय मदवयसे मदवयसे मदवक्ष्यामि मदवदिष्यामि मदवदे तेभ्यो वातमध्यादगुजश्रोतेऽन्या आमनस्य बद्धं मा देवाः वन्दतो पितरो तत्संयोरावृणीमहे गातुयज्ञाय गातुयज्ञपदये देवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातवेदजं छिन्नास्तद्विपदे शान्तिः सहस्रधीरसा पुरुषः सहस्राक्षः सहस्रपात् अत्यतिष्ठद्दशाङ्गुलम् यद्भूतयच्च भव्यम् यदन्नेनातिरोधे अथोऽध्यायागुश्च पुरुषः त्रिपादस्यामृतम् दिवि पादोऽस्येहापपात् पुनः साधनानसने अपि विराजोऽधिपुरुषः भूमिमतो पुरः
देवायज्ञमदन्वद ग्रीष्मैध्मशरद्भविः सप्तास्यादन्वरिदयः तिस्सप्ततमिदः कृताः देवायज्ञन्तन्वानाः विभद्रं पुरुषं वदं तैयज्ञं बर्हिषि प्रोक्सन्न पुरुषं जातमग्रतः तेन देवाय दन्ता साध्यार्दयश्चये तस्माज्जिज्ञात् सर्वभूतः सम्पदं विदधाजं वसोगस्तागस्य क्रियवायव्यान अरण्यां ग्राम्यासये तस्माज्जिज्ञात् सर्वभूतः तस्मानि जग्निरे चण्डागं जग्निरे तस्मादस्वादायन्त एकेतावयादतः आवह जग्निरे तस्माज्जातः तावयः यत्पुरुषं यदतुः कथिताव्यकल्पयन् मुखङ्गिमस्य कौ बाहो आवो रोपाता उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहोराजन्यः कृतः ऊरोददस्येद्वैश्यः मध्यागं शूद्रो अदायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अदायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्यासीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तत मध्यां भूमिर्दिशस्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेदं वरदं महान्तम् आदित्यवर्णं तमसस्त्वपारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताद्यमुदादहार शक्रप्रविद्वां मृदिजस्ततस्रः तमेवं विद्वानमृताय भवति नान्यः पन्थायनाय विद्यते यज्ञेन यज्ञमयदन्तदेवाः तानि धर्माणि प्रथमान्यासन्न देहनागं महिमानः स्वाध्या सन्ति देवाः अद्भ्यः सम्भूतपृथिव्यैरसार्च विश्वकर्मणः समवर्तताते तद्रूपमेते तत्पुरुषस्य विश्वमादानमग्रे वेदाहमेदं वरदं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृताय भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अदायमानो बहुधा विजायते तस्य धीरात्मनिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेदतः यो देवेभ्यः तपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋताय ब्राह्मणे ऋतं ब्राह्मन् जनयन्तः देवाग्रे तदब्रवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवाः सन्वते ह्रीस्तते लक्ष्मीसपत्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याष्टं मनिषाना अमं मनिषाना सर्वं मनिषाना तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानसेभ्यः ऊर्ध्वं जगातवेदं सन्नास्तद्विपदे सञ्जतस्पदे ॐ शान्तिः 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 हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयङ्गामस्वं वरुदानहम् अश्वपूर्वामृतमद्यामस्ति नादप्रबोधिनीं श्रियं देवीमुपक्वये श्रीर्मा देवी ददां तां सोऽस्मितां हिरण्यप्राकारामार्द्राञ्जल तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपक्वये श्रियं चन्द्रां प्रभासाय सदा जनन्तीं श्रियं लोके देवदत्तामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च वाक्याः लक्ष्मीः उभयतमान् देवसखः कीर्तिश्च मलिनासः प्रागुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलान् ज्येष्ठामलक्ष्मीर्नाथयाम्यहम् अबोधिमसमृद्धिं च सर्वान् निर्णत मे गृहात् गन्धत्
తాం హిరణ్యం ప్రబోధం గావో దాస్యోస్వానవిందేయం బురుదానహం యస్వతి ప్రయతో భూత్వా జోయాదాద్యమన్వహం శ్రియ పంచదశర్చంచ శ్రీకామస్స తతం జపేత్ ఆనందః కర్దమస్యేవ చిక్లీత ఇతి విశ్రుతాః హృదయస్తే త్రయః పుత్రాः స్వయం శ్రీరేవ దేవతా పద్మాననే పద్మహూరో పద్మాక్షి పద్మసంభవేత్ येन सौख्यं लभाम्यहम् अस्मदाय सगोदाय धनदाय महाधने धनं मे ददां देवि सर्वसिद्धये पुत्रपौत्रधनं धान्यम् अस्ति स्वादाविघोरथं प्रधानां भवति माता यस्मन्तं करोतु मां चन्द्राभां लक्ष्मीमेषाणां सूर्याभा श्रियमेश्वरे चन्द्रसूर्याग्नि सर्वाभां श्रीमहालक्ष्मीमुपास्महे धनमग्निर्धनं वायुर्धनं सूर्योधनं वसुः धनमेन्द्रो बृहस्पतिर्वरुणं धनमत्सुते वैनतेय सोमं बिब वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनि न क्रोधो न समात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा वर्षन्तु देवि भावरिदिवो भ्रस्य विद्युतः रोहन्तु सर्ववेदान्यमब्रह्मद्विजोदये पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मतलायदाक्षे विश्वप्रिये विश्वमनोनुकूले त्वत्पादपद्मं मयि सन्निधस्व या सा पद्मासनस्था विपुलकटितले पद्मपत्रायदाक्षी गम्भीरावर्तनाभिर्तनभरणमिता शुभ्रवस्तोत्तरीया लक्ष्मी दिव्यैर्गजेन्द्रैर्मणिघनखचिते स्नाविदा हेमकुम्भैः नित्यं सा पद्महस्ता लक्ष्मी क्षीरसमुद्रराजतनया श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेवमणितां लोकैकदेवाङ्गुरां श्रीमन्मन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसितां वन्दे मुकुन्दप्रियां शुद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मीः सरस्वती श्रीर्लक्ष्मीर्वरलक्ष्मी च प्रसन्ना मम सर्वदा वराङ्कुशोपादमुपेदमुद्राङ्करैर्वहन्तीं कमलासनस्तात् पालार्ककोटिप्रतिभान्द्रिनेत्रां वदेहवं वा जगदीश्वरि सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायणे नमोऽस्तुते महादेव्यै च विद्महे धीमहि तन्नो लक्ष्मीः प्रचोदयात् सनः परशुति दुर्गानि विश्वनावेव सिन्धुन्दरितात्यग्निः तामग्निवर्णान् तपसा चरन्तीं वैरोचनीं कर्मफलेषु जुष्टाः दुर्गां देवीं शरणमहं प्रपद्ये सुदरसे नमः अग्ने त्वं पारयानव्योऽस्मान् स्वस्तिभिरवि दुर्गानि विश्वा पूष्वपृथिवी बहुलानर्वे भवारोगाय ननयाय शय्योः विश्वानिनो दुर्गः जातवेदस्सिन्धन्ननावादिरितादिवर्षे अग्नेऽत्रिवन्मनसागरणानास्माकं बोधवितागणोनाः पृतनाचितगं सहमानमुग्रमग्निगुं हवेम परमात्सधस्तात् सरः परिषदति दुर्गानि विश्वाक्षामद्देवो अधिदुरितात्यग्निः प्रज्ञोषिकमीड्याध्वरेषु सनाच्चहोदानव्यष्टदत्सि स्वाञ्जाग्ने तनुवं विप्रयस्सा स्वभ्यञ्जसौभगमायजस्सा गोभिर्जुष्टमयुजो निषिक्तन्दवेन्द्रविष्णोरनुसञ्जरेम नागस्य पृष्ठमभिसंवसानो वैष्णवे लोकयमादयन्तां कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गः प्रचोदयात् यमाददाद्रवसम्रोहणच्युतन्दिवादासंवद्रश्वायादाशुषे याशस्वन्दमाचखादाः वसुम्बलिन्दादे दात्राणीदभिषासारस्वती यं सुष्मे वर्धसखायि वारजत्सानुगिरि ताविषेधोरोर्विधेः आरावदग्निमवासेषु वृत्तिभिः सरस्वती मावेवासे मतीतिभिः सरस्वती फणितो निमर्हय प्रजां विश्वस्य वृषायस्य वायुनाः उदक्षतेभ्यो वनेरविन्दविषमेभ्यो श्रवो वाजिनीवति प्रणो देवी सरस्वती वाचभिर्वाजिनीवति धीनामावित्र्यावत यस्त्वा देवी सरस्वत्युपब्रूते धने हिते इन्द्रन्नभृत्तदौर्ये तन्देवी सरस्वत्या
वावाचे शिवाजिनी तदा पूषवारस्सनिं तस्याः सरस्वती घोरारण्यवर्तने पृथग्रेवश्चतुष्टुतिं यस्यानन्दो हरोदस्वेषश्चारिष्टुरर्नवः अमश्चराजरोरवद विश्वाजिद्विषस्वसुरोरण्यारदावारि अदन्नः एव सूर्याः उत नः प्रिया प्रियासु सप्तस्वासा सुष्टा सरस्वती स्तोम्याभूत् आपपृषे पार्थिवान्निर्रजो अन्तरिक्षं सरस्वती निगस्मात् त्रिशतस्थाः सप्तधातः पञ्चा जाता वर्धयन्ति वाच वाच हव्याभूत् प्रयामा हिम्ना स्वेगीते जुम्नेभिरण्यापसा अपस्साम तथा इव बृहति भुवने कृतोपस्तुत्याः चिकितुषा सरस्वती सरस्वत्यभिनोने शिवस्योमापस्फरी पया सामानाधाक दशस्वानसख्या वेश्याः च मात्तत्क्षेत्राण्यरानानि गन्म पावकारः सरस्वती वाचभिर्वाचिनीवति यज्ञं वष्टुधिया वासो चोदयत्रे सोनृदानां चेदन्ति सुमतीनां यज्ञं दाधे सरस्वती अहोर्णः सरस्वती प्रदेति केतुनां धियो विश्वाविराजति अम्बे तमे नदी तमे देवी तमे सरस्वती अप्रशस्ता इव स्वसि प्रशस्तिमं वनस्कृते आनादिवो बृहदः पर्वदादा सरस्वती यजता यज्ञं देवी दूदुषाना कृताची षड्मा न वाचामुषदीशो नोद वाग्देवी च विद्महे सर्वसिद्ध्यै च धीमहि तन्नो वाणी प्रचोदयात् रात्रि व्यक्षता इति पुरत्रा देव्याक्षरीः विश्वादिश्योदिता और्व्यप्रावदो देव्योद्वदाः ज्योतिषा भजते तमाः निःस्वसारमस्कृतोषजं देव्या इति अपेदोहासते तमाः सानो अद्ययस्या वयं निधेयामन्नविक्ष्मै वृक्षेण वसतिं वयाः स्वादीक्षतनिबद्धन्तो निवक्षिणाः इष्येनासश्चिदर्चिनाः यावया वृक्षा यवयस्ते नमोर्म्ये सारस्वतरा भव उपामापेऽपि सत्तमः कृष्णं व्यक्तमस्थिता देवा इवागां वृणीष्वरो हि दर्दिवः रात्रिस्तोमन्न जिज्ञुषे जयम्बार्पणमस्तु सहनावत सहना भुनक्त सह वीर्यङ्गरवावहै तेजस्विनावधेतमस्तमावद्विषावहै ॐ शान्तिः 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 उपैतमान् देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे लक्ष्मी योगिजनस्य रक्षितजगज्जाले विशाले क्षणे प्रालेयामपटीरकुङ्कुमलसत्कर्पूरमिश्रोदकैः गोक्षीरैरविनारिकेलशैलेषु निराजनानन्तरं शुद्धादमनीयं समर्पयामि करोमि जगदम्ब विश्वपालिनी माता की जय। कात्यायनाय विद्महे कन्याकुमारी
నీరాజనానంతరం శుద్ధ ఆచమనీయం సమర్పయామి నమస్కరోమి జయ బలో విద్యా సరస్వతి మాతాకి ధైర్యం విశ్వమే నిర్వపతి యజ్ఞో వై విష్ణుః యజ్ఞ ఏవాంతరః ప్రతిష్ఠతి స్తోత్ర జుహోతి విష్ణవే స్వాహా యజ్ఞాయ స్వాహా प्रतिष्ठायै स्वाहेति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् वाग्देव्यै च विद्महे सर्वसिद्ध्यै च धीमहि तन्नो वाणी प्रचोदयात् हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात् यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः श्री महाकाली महालक्ष्मी समेत श्री विद्या सरस्वत्यै नमः वेदोक्त दिव्य सुवर्णान्त पुष्पाञ्जलिं समर्पयामि अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष वागीश्वरी श्री महाकाली महालक्ष्मी समेत श्री विद्या सरस्वत्यै नमः आत्मप्रदक्षिणपूर्वक नमस्कारान् समर्पयामि छत्रम् आच्छादयामि चामराभ्यां बीजयामि नृत्यं दर्शयामि दर्पणं दर्शयामि गीतं श्रावयामि आन्दोलिकानारोहयामि अश्वानारोहयामि गजानारोहयामि समस्तराजोपचार देवोपचार भक्त्युपचार शक्त्युपचार मन्त्रोपचार तन्त्रोपचार पूजा समर्पयामि यस्य स्मृत्यादनामो ज्ञातमः पूजा क्रियादिषु यूनं सम्पूर्णताय सद्यो वर्तेतमच्युतम् प्रातःकालान्योन्य ब्राह्मण सहायेन श्री सूक्त पूजा विधानेन इच्छाशक्ति ज्ञानशक्ति क्रियाशक्ति स्वरूपिणी श्री महाकाली महालक्ष्मी समेत श्री विद्या सरस्वती देवता नित्यवाराभिषेचनानन्तरं मूला नक्षत्र पर्वदिन समये विशेष अलङ्कारार्चनेन भगवती सर्वात्मिका श्री महाकाली महालक्ष्मी समेत श्री विद्या सरस्वती देवता सुप्रीणातु एतत् फलं श्री परमेश्वरार्पणमस्तु ओम पर्याप्त्या अनन्तराजाय सर्वस्तोमोति रात्र उत्तम महद्भवति सर्वस्यात्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयति शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति అందరూ కూడా నమస్కారం చేస్తూ చెప్పండి అపరాధ సహస్రాణి క్రియంతే అహర్నిశం మయా దాసోహం ఇతి మాం మత్వా క్షమస్వ వాగీశ్వరి మమ అపరాధ ప్రార్థన నమస్కారాన్ సమర్పయామి కేవలో విద్యా సరస్వతి మాతాకి ఈరోజు అమ్మవారి యొక్క నక్షత్రం మూలా నక్షత్రం ప్రాతకాలంలో విశేషమైనటువంటి ద్రవ్యాలతోని అభిషేకం చేయడం జరిగింది. తదనంతరం ఇప్పుడు అలంకార ఆడ కూడా తీసుకున్నా Thank you.